शम्भुवे नमस्तुभ्यमुत्पाद्यात्मानमात्मनि स्वात्मनैव तथोद्भूत वृत्तये चिन्त्यवृत्तये नमस्ते जगतां लक्ष्मी लक्ष्मीभर्ते नमोऽस्तु ते विदां वर नमस्तुभ्यं नमस्तु नमस्ते वदतां वर कर्मशत्रुघणं देव मामनन्ति मनीषिणः त्वामह नमत्सूरिणमौलि भामालाभ्यर्चितक्रमं ध्यानद्रूघण निर्भिन्न घनघाति महातरुः अनन्त भव सन्तान जया दासीरनन्त दजि त्रैलोक्य निर्जयावाप्त दुर्दर्प्यामतिदुर्जयम मृत्युराज विजिद्सी जिन मृत्युंजयो भवान् विधुताशेष संसार बंधनो भव्यारेस्तमीशोसी जन्म मृत्यु कृत मृत्युजरांत विजयाशेष तत्वेदिथोथि केेवलाख्यम त्रिनेत्रोसि तमीशिता त्वामन्धकान्तकम्प्राहुर्मोहान्धासुरमर्दनात् अर्धं ते नारयो यस्मा दर्धनारीशरोऽस्यतः शिवः शिवपदाभ्यासात् दुरिक्तारी हरः शङ्करः कृतशमलोके शम्भवस्त्वं भवन्सुखे वृषपूसि जगज्येष्ठः पुरुः पुरु, पुरु, पुरु गुणोदयैः नाभेयो नाभिसम्भूते ऋष्वाकुकुलनन्दनः त्वमेकः पुरुषस्कन्धस्त्वं द्वे लोकस्य लोचने त्वं त्रिधा बुद्धसन्मार्गस्त्रिज्ञस्त्रिज्ञानधारिकः चतुःशरणमाङ्गल्य मूर्तिस्त्वं चतुरस्रधीह पञ्चब्रह्म मयो देवः पावनस्त्वं पुनीहि मां स्वर्गावतरणे तुभ्यं सद्यो जातात्मने नमः जन्माभिषेकवामाय वामदेव नमोऽस्तु ते संनिश्रान्तावघोराय परमप्रशाममीयुषे केवलज्ञानसंसिद्धा ईशानाय नमोऽस्तु ते पुरस्तत्पुरुषत्वेन विमुक्तिपदभागिने नमस्तत्पुरुषावस्थां भाविनीं ते व्यवीभते ज्ञानां वर्णनिर्हासान् नमस्तेऽनन्त चक्षुषे दर्शनं वर्णोच्छेदान् नमस्ते, नमस्ते विश्वदेशनि नमो दर्शनमोहग्ने शायिकामलद्रेष्टये नमश्चारित्रमोहग्ने विरागाय नमस्तेऽनन्तवीर्याय नमोऽनन्तसुखात्मने नमस्तेऽनन्तलोकाय लोकालोकावलोकिने नमस्तेऽनन्तदानाय नमस्तेऽनन्तलब्धये नमस्तेऽनन्तभोगाय नमोऽनन्तोपभोगिने नमः परमयोगाय नमस्तोऽभ्यमयोनये नमः परमपूताय नमस्ते परमर्षय नमः परमविद्याय नमः परमतर्चिदे नमः परमतत्त्वाय नमस्ते परमात्मने नमः परमरूपाय नमः परमतेजसे नमः परममार्गाय नमस्ते परमेष्ठिने परमधिजुषे धाम्ने परमज्योतिषे नमः नमः पारे तमः प्राप्त धाम्ने परतरात्मने नमः क्षीणकलङ्काय क्षीणबन्ध नमोऽस्तु ते नमस्ते क्षीणमोहाय क्षीणदोषाय ते नमः नमः सुगतये तुभ्यं शोभनां गतिनीयुषे नमस्ते तीन्द्रियज्ञान सुखायानिन्द्रियात्मने काय बन्धननिर्मोक्षा गतायाय नमोऽस्तु ते नमस्तुभ्यमयोगाय योगिनामधियोगिनी अवेदाय नमस्तुभ्य मकषायाय ते नमः नमः परमयोगीन्द्र वन्दिताङ्ग्रि द्वयायते नमः परमविज्ञान नमः परमसंयमः नमः परमदृग्दृष्ट परमार्थाय तायिने नमस्तुभ्य मलिष्याय शुक्ललेश्यांशक स्पृशे नमो भव्येतरावस्था व्यतीताय विमोक्षिणे संज्ञसंगी द्वयावस्था व्यतिरिक्तामलात्मने नमस्ते वीतसंज्ञाय नमः शायिकधृष्टे अनाहाराय तृप्ताय नमः परमभाजुषि व्यतीताशेषदोषाय भवाभेः पालनीयुषि अजराय नमस्तुभ्यं नमस्तेऽस्तादजन्मनि अमृत्यवे नमस्तुभ्य मचलायाक्षरात्मने अलमास्तां गुणस्तोत्र मनन्तास्तावता गुणाः त्वां नाम स्मृतिमात्रेण एवं स्तुत्वा जिनं देवं भक्त्या परमाया सुधी पठेदष्टोत्तरं नाम्नां सहस्रं पापशान्तै इति प्रस्तावना श्रीमद् आदिशतम् प्रसिद्धाष्ट सहस्रेध लक्षणं त्वाङ्गिरां पतिं नाम्नामष्ट सहस्रेण श्रीमान् स्वयं भूर्वृषभः शम्भवः शम्भुरात्मभू स्वयं प्रभः प्रभुर्भोक्ता विश्वभूरः पुनर्भवः विश्वात्मा विश्वलोकेशो विश्वा विश्व चक्षुराक्षर विश्व विश्वविदेश विश्वनीरन विश्वृश्वा विभुधातालोचन विश्वव्याद शाश्वत विश्व मुखा विश्वर्मा जगज्ज्येष्ठो विश्वमूर्तिर्जिनेर विश्व विश्वभूतेशो विश्वज्योतिरनी जिनोजिमूरमेयात्मा जगत्पति पुरुषो ब्रह्मा पञ्चब्रह्ममयः शिवः परः परतरः सूक्ष्मः परमेष्ठी सनातनः स्वयं ज्योतिरजो जन्मा ब्रह्मयोनिरयो निजः मोहारिविजयीजेता धर्मचक्रीदयाध्वजः रनंतात्मा योगी योगीश्वराजि तत्व ब्रह्मोद्या विद्यपीशर शुद्धो बुद्धः प्रबुद्धात्मा सिद्धार्थ सिद्ध सिध्षा, शासन सिद्ध सिद्धांत विधेय सिध्यो जगदिता सतिष्णुरच्युत नभ विष्णुरभवोदव प्रभुष्णुरजोर्जरियो वाजिष्णुरधी व्यय विभाव सुर स्वयं परमात्मा परम ज्योतिजगत् ओं श्रीमलाशतम अर्घं नर्पाईति स्वाहा दिव्य भाषापतिर्दिकूत शासन पूता परम ज्योतिर्धर्माध्यक्षपतिर्भगवान्ह रजा विरजाशुचि तीर्थकृत कवीशान पूजार स्नातकोमल अनती स्वयं बुद्धा प्रजापति मुक्त शक्त निराबाधो निष्कलो भुवनेश्वर निरञ्जनो जगज्योतिर्निरुक्तोऽपि रनामयः अचलस्थिति रक्षोभ्यः कूटस्थस्थाणुरक्षयः अग्रणीर्गामणिता प्रणेता न्यायशास्त्रिकृत्

सर्वोकजि सुगति सुश्रुत सुश्रुक् सुवाक्सूरी बहुश्रुत विश्रुत विश्व पादो विश्वीर्ष सुचेवा सहस्रशीर्ष क्षेत्र सहस्राक्ष सहस्रपा भूतभव्य भवदर्ता विश्वव्यामह ॐ ्रीं श्री दिव्यादिशतं अर्ह्यं निर्वपामीति स्वाहा स्थविष्ठः स्थविरो पृष्ठः प्रेष्ठो वरेष्ठधीः श्रेष्ठो गरिष्ठो वहिष्ठः श्रेष्ठोऽष्ठो गरेष्ठगीः विश्वकृद् विश्वसिद् विश्वे विश्वभुग् विश्वनायकः विश्वाशीर्विश्वरूपात्मा विश्वजिद्विजितान्तकः विभवो विभयो वीरो विशोको विजरोचरन् विरागो विरतो सङ्गो विविक्तो वीतमसरः विनेय जनता बन्धुर्विलीनाशेषकल्मषः वियोगो योग विद्वान् विधाता सुविधे सुधीः शान्तिभा पृथिवी मूर्तिः शान्तिभाक्सलिलात्मकः वायुमूर्तिरसङ्गात्मा वह्निमूर्तिरधर्मधक् सुयज्वा यजमानात्मा सुत्वा सूत्रामपूजितः ऋत्विज्ञपतिर्याज्यो यज्य यज्ञाङ्गमृतं हविः व्योम मूर्तिरमूर्तालोचल सोम मूर्ति्यामा सूर्यमूर्ति महाप्रभ मंत्री मंत्री मंत्र मूर्तिरनगतंत्रस्तंत्रत कृता सत्त्यतृत्यत क्रतु नित मृत्युंजो मृत्यु रमृतात्मा मृतो ब्रह्म निष्ठ पर्रह्म ब्रह्मत्मा ब्रह्म संभव महाब्रह्म पतिर्ब्रेट सुप्रसन्नः प्रसन्नात्मा ज्ञानधर्म प्रभु प्रशमात्मा प्रशान्तात्मा पुराण पुरुषोत्तमः ॐ व्रीं श्री स्थविष्ठादिशतम् अर्ह्यं निर्पपामीति स्वाहा महाशोक ध्वजोशोकः कः स्रष्टा पद्मविष्टरः पद्मेशः पद्मसम्भूतिः पद्मनाभेदनोत्तरः पद्मयोनिर्जगत्योनिरित्यः स्तुत्यः सुतीश्वरः स्तवनार्हो ऋषिकेशो जित कृतक्रियः गणाधिपो गणच्येष्ठो गण्यः पुण्यो गणाग्रणीः गुणाकरो गुणाम्बोधिर्गुणज्ञो गुणनायकः गुणादरी गुणोच्छेदी निर्गुणः पुण्यगीर्गुणः शरण्यः पुण्यवाकूतो वरेण्यः पुण्यनायकः अगण्यः पुण्यधीर्गुण्यः पुण्यकृतपुण्यशासनः धर्मा धर्मारामो गुणग्रामः पुण्यापुण्यनिरोधकः पापापेतो विपापात्मा विपामा वीतकल्मषः निर्गन्द् निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्मेशो निराहारो निष्क्रियो निरुप्ल निष्को निरस्तना निर्धतागो निरासव विशालो विपुल ज्योतिरतुलचिन्त्या वैभव सुसंवृत सुगुप्ता सुपुत सुनयत तो विद्यो महाविद्यो मुनि परकृ पति धीशो विद्या निधि साक्षी विनेताहताक पिता पिता मह पाता पवित्र पावनो गतिताष वो वर्ो वरदमा कवि पुराण पुषो वर्षीयान ऋषभ प्रतिष्ठा प्रसवो हेतु भुवनैक पितामह ओं ह्रीं श्री महाशोक ध्वजाशत अर्घ्यम निर्वपाती स्वाहा श्री वृक्ष लक्षण लक्षण लक्षण्य शुभ लक्षण निरक्ष पुंडरी काक्ष सिद्धिद सिद्ध संकल्प सिद्धात् सिद्ध साधन बुद्ध बुद्ध्यो महाबोधिह वेद विद जात रूपो वे वेद विद्वेद्यो जातूपो विदर वेद वेद्य स संवेद्यो वदतां वता अनादी धनो व्यक्तौ व्यक्तवा व्यक्त, व्यक्त शासन युगादी युगाधारो युगाज अतीन्द्रोतीन्द्रियंद्रो महेन्द्रोतीियाद अनीन्द्रियोंद्राचो महेन्द्र महि महा उद्भव कारण कर्ता पारगो भवता अगयोग नम गुह्यम पराध्य परमेशर अनंतर्धी रेयर्धि रचिन्धि समग्रधी प्राग्रय प्राग्रहरोभ्य प्रत्यग्रोग्रयोग्रिमो ग्रज महातप महातेज महोदर्को महोदय महायश महाधाम महाधैर्यो महावीर्यो महासंपन्महाबल महाशक्तिर्महाज्योतिर्महाभूतिर्महाद्युति महामतिर्महानीतिर्महाशान्तिर्महादयः महाप्राज्ञो महाभागो महानन्दो महाकविः महामहामहाकीर्तिर्महाकान्तिर्महावपुः महादानो महाज्ञानो महायोगो महागुणः महामहपतिः प्राप्त महाकल्याणपञ्चकः हार्याधीशो महेश्वरः ॐ श्रीं श्री वृक्षलक्षणादिशतम् अर्घ्यं निर्वपामीति स्वाहा महामुनिर्महामौनी महाध्यानि महादमः महाशमो महाशीलो महायज्ञो महामखः महाव्रतपतिर्मय्यो महाकान्तिधरोऽधिपः महामैत्रीमयोमेयो महोपायो महोमयः महाकारुणिको मन्ता महामन्त्रो महायतिः महानादो महाघोषो महेजो महसाम्पतिः महाधराधरो धुर्यो महौदार्यो महिष्ठवाक् महात्मा महसान्धाम महर्षिर्महितोदयः महाक्लेशाङ्कुशः शूरो महाभूतपतिर्गुरुः महापराक्रमो नन्तो महाक्रोध रिपूर्वशी महाभावाभिसन्तारी महागुणाकरः महा शान्तो महायोगीश्वरः शमी महाध्यानपतिर्ध्याता पतिर्ध्याता महाधर्मा महाव्रतः महाकर्मारिहात्मज्ञो महादेवो महेशिता सर्वक्लेशापः साधुः सर्वदोषहरो हरः असङ्ख्येयो प्रमेयात्मा श्रमात्मा प्रशमातरः सर्वयोगीश्वरो चिन्त्यः श्रुतात्माविष्टरस्रवाः दान्तात्मादमतीर्थेशो योगात्मा ज्ञानसर्वगः प्रधानमात्मा प्रकृतिः परमः परामोदयः प्रक्षीणबन्धः कामादिः क्षेमकृतक्षेमशासनः प्रणवः प्रणतः प्राणः प्राणदः प्रणतेश्वरः प्रमाणं प्रणिधिर्दक्षो दक्षिणोधरयुर्धरः आनन्दो नन्दनो नन्दो वन्द्यो निन्द्योऽभिनन्दनः कामः कामदः काम्यः कामधेनोरविञ्जयः ॐ ह्रीं श्री महामुन्यादिशतम् अर्घ्यं निर्वपामीति स्वाहा असंस्कृतस्तु संस्कारः प्राकृतो वैकृतान्तकृत् अन्तकृत्कान्तगुहकान्तश्चिन्तामणि अभीष्टदः अजितो जितः कामारि रमितोमिताशासनः जितक्रोधो जितामित्रो जितक्लेशो जितान्तकः जिनेन्द्रः परमानन्दो मुनीन्द्रो दुन्दुभे स्वनः महेन्द्र वन्द्यो योगीन्द्रो यतीन्द्रो नाभिनन्दनः नाभेयो नाभिजो जातः सुव्रतो मनुरोत्तमः अभेद्यो नत्ययो नाश्वा नदिकोधि गुरुः सुधीः सुमेधा विक्रमी स्वामी दुराधर्शो निरोत्सुकः विशिष्टः शिष्टभुक्षिष्टः प्रत्ययः कामनो नघः शेमिः शेमङ्करोषय्यः क्षेमधर्मापतिः शमी अग्रायो ज्ञाननिग्राह्यो ध्यानगम्यो निरोत्तरः सुकृतिधातुरिद्यार्हः सुनयश्चतुराह्ननः श्रीनिवासश्चतुर्वक्त्रश्चतुरास्यश्चतुर्मुखः सत्यात्मा सत्यविज्ञानः सत्यशासनः सत्याशी सत्यसन्धानः सत्यः सत्यपरायणः स्थेयां स्थवीयान् नेदीयान् दवीयान् दूरदर्शनः अणोरणीयानानानुर्गुरुराद्योगरीयसाम् सदा सदाग सदा तृप्ता सदा शिव सदा गति सदा सौख्य सदा, सदा विद्य सदोदय सुघोष सुमुख सौम्य सुखद सुत सोहृद सुगुप्त गुप्ति हृद लोकाध्यक्षो लोकाध्यक्षोदमीशर ओं रीं श्री असंस्कृता अर्घ्यं निर्वपमी स्वाहा बृहद बृहस्पतिर्वाग वाचस्पतिदारधी मनीषीषण धीमा शेमुशीशो गिरांपति नईको नयोत्ंगो नईका अविय प्रतर्याक्यात्मात ज्ञानगर्भो दयागर्भो रन गभ प्रभास्वर पद्मगर्भो जगद्गर्भो हेम गर्भ सुदर्शन लक्ष्मीवांसदशाध्यक्षो दृढीयानेन ईशिता मनोहरो मनोज्ञाङ्गो धीरो गम्भीरशासनः धर्मयूपो दयायागो धर्मने धर्म नेमिनीश्वरः धर्मचक्रायुधो देवः धर्मः धर्मघोषणः अमोघवागमोघाज्ञो निर्मलो मोघशासनः सुरूपः सुभगस्यागी समयज्ञः समाहितः सुस्थितः स्वास्थ्यभागस्वस्थो नीरजस्को निरोद्धवः अलेपो निष्कलङ्कात्मा वीतरागो गतस्पृहः वशेन्द्रियो विमुक्तात्मा निः सपत्नो जितेन्द्रियः प्रशान्तोऽनन्तघामर्षिर्मङ्गलम् मदहानघः अनीदृगुप्माभूतो दिष्टिर्दैवमगोचरः अमूर्तो मूर्तिमानेको नैको नानैकत अध्यात्मगम्यो गम्यात्मा योगविद्यो विवन्दितः सर्वत्रगः सदाभावी त्रिकालविषयार्थिदृक् शङ्करः शंवदो दान्तो दमी अधिपः परमानन्दः परात्मज्ञः परापरः त्रिजगद वल्लोंच्यस्त्रिजगद मंगलोदय जगत पति पूज्यांगोकाग्रहशिखा मणि ओं रीं श्री अरिहं शतम अर्घंपाही स्वाहा कालदर्शी लोकेशो लोकधाता दृढ़ व्रत सर्वोकादिग पूज्य सर्वोकसारथि पुराण पुरुष पूर्व कृत पूर्वांग स्तर आदिदेव पुराणाद्य पुरुदेवधिदेवता युग मुखो युग ज्येष्ठो युगा, युगा स्थितिदेशक कल्याण वर्ण कल्याण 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 लक्षण कल्याण प्रकृतिदीप्त कल्याणत्मा विकलमश विकलंक कलातीत कलिलग्न कलाधर प्रज्ञ सर्वगो जगद ग्रग चरा चर गुरुर्गोप्यो गूढ़ात्मा गूढ़ गोचर सद्यो जाता प्रकाशात्मा जलज्वलन स आदित्यवर्णो आदिवर्णो भरमा सुप्रभा कनक प्रभ सुवर्ण वर्णो रुक्मा भ तपनीय निभस्तुंगो बालार्का भो नल प्रभ संध्या भ्रभ कर छवि निष्ठप्त कनक सन्निभ हिरण्य स्वर्णाभ शातकुंभ निभ प्रभ द्युम्ना ुति शिष्टेष्टिद स्पष्टाक्षर शाह शत्रुघ्नो प्रतिभोमो प्रशा शासो मुनीचेषिव ताति शिव प्रद शांतिद शांति पृच्छा कामित प्रद शेयो निधिधिष्ठान मष प्रतिष्ठि सुस्थिस्थावर स्थाणु प्रथीयान प्रथि पृथु ओं श्री ऋकाल दर्शाशतम अर्घ्यं निर्वपावी स्वाहा दिगवसावातरशनो निर्ग्रन्थेशो निरम्बरः निष्किञ्चनो निराशंशो ज्ञानचक्षुरमो मुहः तेजोराशीरनन्तौजा ज्ञानाभिशीलसागरः तेजोमयोमितज्योतिर्ज्योतिमूर्तिस्तमोपहः जगच्चूडामणिर्दीप्तः संवानविघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः

निर्घ्नो निश्चलवसलोकोत्तरो लोक धीर चुरपारधी धीरधीरबुदन मग शुद्ध सुनृतपूतवाक् प्रज पारित प्राजो यतिर्नियम भदन तो भद्रकृतभ्र कल वृक्षो वर प्रदूलतकर्मा कर्म काणि कर्मण्य कर्मठ प्रांशुर्े आदेश विचक्षण अनंतक्तिरछेदिकोचन त्रिनेस्तकस्क्ष केवल ज्ञानवीषण समन्तभद्रः दयानिधिः सूक्ष्मदर्शी जितानङ्गः कृपालुरधर्मदेशकः शुभं युः सुखसाधूतः पुण्यराशीरणामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः ॐ व्रीं श्री देवासाद्यष्टोत्तर्षम् अर्ह्यं निर्वपामीति स्वाहा धामना पते तवा मूनी नागमको विदय समुचितानुध्यायन पुमास्मृतिर्भव गोचर गिराम साम गोचरो मत स्कथप्य सन्दिग्धम तत्भल लभे तम तो जगद्दंधुस्तमी जगद्भिष तम तो, तो जगद्धाता तमोसी तो त्वमेकं जगतां ज्योतिस्त्वं द्विरोपोपयोगभाक् त्वं त्रिरूपैकमुक्त्यङ्गः सोथानन्दचतुष्टयः त्वं पञ्च ब्रह्म तत्त्वात्मा पञ्च कल्याणिनायकः षड्भेदभावतत्त्वज्ञस्त्वं सप्त नयसंग्रहः दिव्याश्च गुणमूर्तिस्त्वं नव केवला दशावतार निर्धार्यो मां पाहि परमेश्वर युष्मन्नामावली दृग्ध विलसत्स्तोत्रमालया भवन्तं परिवस्यामः प्रसीदानुगृहाणनः इदं स्तोत्रमनुसृत्य पूतो भवति भाक्तिकः यः सम्पाठं पठत्यं णभाजनम् ततः सदेदम पुण्यार्थी पुमान् पाठतु पुण्यधिः पौरुहूतीं श्रियं प्राप्तुं परमाभिलाषुकः स्तुत्वेति मघवादेवम् चराचर जगद्गुरुम् ततस्तीर्थ विहारस्य व्यद्याप्रस्तावनामिमम् स्तुतिः पुण्यगुणोकीर्तिः स्तोता भव्यः प्रसन्नधिः निश्चिताथो भवान् सुत्यः फलम् नैश्वेयसं सुखम् यः स्तुत्यो जगतां त्रयस्य न पुनः स्तोता स्वयम् कस्यचित् ध्येयो योगि जनस्य यश्च नितराम् ध्याता स्वयम् कस्यचित् यो नन्दिन नयते नमस्कृतिमलम् नन्तव्यपशेषणः स श्रीमान् जगताम् त्रयस्य च गुरुर्देवः पुरुः पावनः तं देवं त्रिदशाधिपाचितपदम् घातिशयानन्तरम् प्रोथानन्तचतुष्टयं भव्याजिनी भव्याजिनीनामिनः मानस्तम्भ विलोकनानत जगन् मान्यन् त्रिलोकीपतिम् प्राचिन्त्य बहिर्विभूतिमनखम् भक्त्या प्रवन्दामहे भक्त्या प्रवन्दामहे